जय सोमनाथ। महानयं प्रमोदस्य अवसरः यद्वयं श्री सोमनाथ संस्कृत विश्वविद्यालयस्य परिवारजनाः प्रतिवर्षमिव अस्मिन्नपि वर्षे संस्कृतसप्ताहस्य विश्वसंस्कृतदिनस्य च महोत्सवं परिपालयामः। अस्मिन् महोत्सवे अस्माकं वेरावल गिर सोमनाथ जिला स्थित सर्वेषां विद्यालयीय महाविद्यालयीय छात्राणां कृते संस्कृत स्पर्धाः, गानस्पर्धा, सम्भाषणस्पर्धा, सम्भाषणवर्गाः, भाषणस्पर्धाः, लेखनस्पर्धाश्च आयोज्यन्ते, यत्र सर्वेषां नागरिकाणां पूर्णसहयोगः वर्तते। अतः अस्मिन् अवसरे सर्वानपि सभ्यनागरिकान् अहं हार्दम् अभिनन्दामि, अभिवन्दामि च। पुनः अस्माकं संस्कृतं न केवलम् एका भाषा वर्तते, अपि च इदं संस्कृतं भारतीयज्ञानपरम्परायाः आधारभूतं वर्तते। भारतीयसंस्कृतेः मूलं वर्तते। इयम् आश्रित्य अस्माकं भारतीयसंस्कृतिः अद्य समृद्धा वर्तते, परिपूर्णा वर्तते। अतः संस्कृतं सर्वे यदि अभ्यासं कुर्मः तर्हि अवश्यम् अस्माकं विकसितराष्ट्रनिर्माणे अस्माकं पूर्णसहयोगः भविष्यति। यतोहि विकसितराष्ट्रनिर्माणे संस्कृतस्य अवदानम् अनिवार्यं वर्तते, संस्कृतस्य आवश्यकता अनिवार्यं वर्तते। ज्ञानविज्ञानहृदयस्य भाषा इयं संस्कृतभाषा अस्माकं व्यक्तित्वं विकासयति, अस्माकं चरित्रं निर्माति। अतः एतादृशी उपकारिणी इयं भाषा, तस्मात् वयं सर्वे सङ्कल्पं कुर्मः, संस्कृतेन एव वदामः, संस्कृतेन एव व्यवहरामः, संस्कृतस्यैव संरक्षणं संवर्धनं कुर्मः। तेनैव सह भारतीय ऋषिविद्यायाः प्रचारप्रसारे कृतसङ्कल्पाः भवामः इति उक्त्वा भवतः सर्वान् पुनः एकवारम् अभिनन्द्य अभिवन्द्य संस्कृतस्य सेवायाम् आत्मानं नियोजयन्नहम् अत्यन्तम् आनन्दम् अनुभवामि। जयतु भारतं, जयतु संस्कृतं, जयतु सोमनाथः।